दिवंगत कीर्तिमूर्तयः विदित वेदितव्याः प्रख्यात यशसः श्रीमन्तः मधुसूदन ओझा महोदयाः तैः रचितः रजोवाद नामकः ग्रन्थः। तत्र भवद्भिः महामहोपाध्याय विद्यावाचस्पति बिरुदभाजैः जयपुर राजपंडितैः मधुसूदन ओझा महोदयैः नासदीय सूक्तम् आधारीकृत्य विश्वसृष्टि प्रतिपादन पूर्वकं स्वतंत्रतया कारिकारूपेण रजोवाद नामक ग्रंथः व्यरचि। एते ओझा महोदयाः आजीवनं वेदविद्या अध्ययनार्थमेव कालम् अयापयन्। 50 वर्षाणि यावत् अध्ययन संशोधनादिकं विधाय ऋग्वेदीय तत्त्वं सर्वं सरल संस्कृत भाषया सार्वजनीनम् अकुर्वन्। आशुकवययेते द्राक्षापाकमिव सरसं सुश्राव्यं च काव्यं ब्रह्मसिद्धान्तः दशवादरहस्यम् इत्यादि नाम्ना अरचयन्। न केवलम् एते वेदविदग्रेसराः अपितु शास्त्रमर्मज्ञाः कविपण्डिताश्च। भगवद्यामुनाचार्याणां वचनमेकम् ओझा महोदयान् ज्ञात्वा स्मर्यते। न वयं कवयस्तु केवलं न वयं केवलतन्त्रपारगाः अपितु प्रतिवादिवारण प्रकटाटोपविपाटनक्षमाः इति। अतीते शतकेऽपि एतादृशाः विद्वदग्रेसराः स्वपाण्डिती विभवेन अस्मान् उदबोधयन् इति नूनमस्माकं सौभाग्यस्य अयं विषयः। एतेषां कृतीनां सार्वजनीनता सम्पादनाय अन्तर्जालीय माध्यमेन राष्ट्रीय संगोष्ठीम् आयोज्य सारस्वत सेवां विदधति श्री शंकर शिक्षायतन वैदिक केन्द्रं तदधिकारिभ्यः संगोष्ठी निर्वाहकेभ्यः श्रीमद्भ्यः डॉक्टर मणिशंकर द्विवेदी, डॉक्टर लक्ष्मीकांत विमलः, डॉक्टर संतोष कुमार शुक्ल महोदयः एवं अग्रज व्याख्यातृभ्यः सर्वेभ्यः सहर्षं प्रशंसापूर्वकम् अभिनंदन अभिवादनानि समर्पयामि। संगोष्ठ्यामस्यां ममापि भागप्रदानाय आत्मीयम् आथमर्ण्यं च निवेदयामि। श्रीमद्भिः पंडित मधुसूदन ओझा महोदयैः ऋग्वेदीय नासदीय सूक्तानुसारेण संहितानां पुराणानां च आधारेण रजोवाद नामक ग्रंथः 9 श्लोक परिमितः व्यरचि। अयं च ग्रंथः विद्वत्तल्लजैः श्रीमद्भिः वासुदेव अग्रवाल महाशयैः संपाद्य वाराणसीय हिंदू विश्वविद्यालये नेपाल राज्य संस्कृत ग्रंथमालायां 7म ग्रंथत्वेन 65 वर्षेभ्यः पूर्वं 64-19 वर्षे प्रकाशन्नीतः। एवमेव जयपुरवासिभिः राजपण्डितैः मधुसूदन ओझा महोदयैः ऋग्वेदनासदीय सूक्ताद्याधारेण विवरणरूपेण 10 वादग्रन्थाः व्यलेखिषत। ते च सदसद्वादः, रजोवादः, व्योमवादः, परापरवादः, आवरणवादः, अंभोवादः, अमृतमृत्युवादः, अहोरात्रवादः, दैववादः, संशयवादश्चेति 10। एते सर्वे वादाः मिलित्वा वादरहस्य नाम्ना एकीकृत्य समग्रथ्यन्त। एतेषां विद्वद्वरेण्यानाम् अपरोऽपि ग्रन्थः ब्रह्मसिद्धान्तनामकः विश्वहिन्दू काशी हिंदू विश्वविद्यालय द्वारा एतत् पूर्वमेव प्रकाशितः। रजोवाद ग्रन्थे
ऋग्वेदम् आधारीकृत्य जगत्सृष्टि प्रकारः प्रत्यपादि। उपोद्घातरूपः आदिसर्गः, विश्वसृट्सर्गः, भूतसर्गः इति त्रिधा अयं ग्रन्थः विभज्य व्यरचि। रजः विश्वसृष्टेः कारणम् इति अत्र प्रतिपाद्यते। रजो नाम रजशब्दस्य बहवः अर्थाः प्रतिपादिताः पूर्वं, परन्तु सृष्टिप्रकरणे सम्बद्ध अर्थः अनुरीत्येव वक्तव्यम्। तच्च जालसूर्यमरीचिस्तं यत् सूक्ष्मं दृश्यते रजः तस्य षष्ठतमो भागः परमाणुरीतिरितः इति परमाणुनिर्वचनावसरे रजशब्दः साक्षात् उल्लिखितः। तत्र रजो नाम रेणुरित्येव वक्तव्यं, परमाणुरित्यर्थः। परमाणुकारणतावादः वेदेन नासदीयसूक्ते प्रोक्त इति तद्विवरणमत्र निरूप्यते। वैशेषिकैरपि अयं परमाणुकारणतावादः आश्रितः। ईश्वरस्य सुसृक्षया अणुषु क्रिया जायते, ततः अणुद्वयसंयोगः, द्वाभ्याम् अणुभ्यां द्व्यणुकम् उत्पद्यते, त्रिभिः द्व्यणुकैः त्रेणुकं, चतुर्भिः त्र्यणुकैः चतुर्णकम् इत्येवं रीत्या महान् पृथिव्यप्तेजो वायुव्यात्मकभूतसर्गः जायत इति तन्मतम्। अणवो अत्र रजशब्देन उद्दिष्टाः। अणवः द्व्यणुकाश्च अतीन्द्रियाः, तदारब्धाः त्रेणुकादयः इन्द्रियगोचराः, प्रत्यक्षविषया इत्यर्थः। अणुषु अणुत्वं, त्रेणुकादिषु च महत्त्वं तैः स्वीक्रियते। अणुत्वमहत्त्वे तु विरुद्धधर्मौ, तयोः विरुद्धयोः कथं कार्यकारणभावः प्रसजत इति प्रश्नः उदेति। सर्वथा परिमाणमित्येतत् स्वारब्धस्य स्वसजातीय स्वोत्कृष्टपरिमाणं जनयति इति नियमः। तदनुसारेण अणोरारब्धः अणुतरः स्यात्। कथं तर्हि त्रेणुके महत्त्वम्? अयं प्रश्नः वैशेषिकैः इत्थं सुसमाहितः। त्र्यणुकादतिरिच्य अपरत्र सर्वत्र परिमाणं स्वसजातीय स्वोत्कृष्टपरिमाणजनकम्। त्र्यणुके तु परिमाणं न द्व्यणुकपरिमाणजन्यम्, अपि तु त्र्यणुकगत अवयवषट्वसङ्ख्यैव त्र्यणुके परिमाणम् उत्पादयति इति ते स्वीकुर्वन्ति। तदेव उच्यते कारिकावल्यादिषु विश्वनाथपञ्चाननभट्टाचार्यैः पारिमाण्डल्यभिन्नानां कारणत्वम् उदाहृतम् इति। पारिमाण्डल्यं नाम परमाणोः परिमाणं, तत्तु कस्यापि कारणं न भवति, परन्तु परमाणवः महद्द्रव्यारम्भकाः भवन्ति इति तेषां कारणत्वम् अङ्गीकृतम्। तस्य सर्वस्य अणुकारणवादस्य आधारः ऋग्वेदादिषु वरीवर्ति इति स वादः सर्वोऽपि प्रामाणिकः वैदिकः इति निश्चेतुं शक्यते इति सर्वं सुस्थम्। वेदान्तिनोऽपि जगदुत्पत्तिक्रमे अणुपरिमितानां भूततन्मात्राणामेव कारणत्वम् अभ्युपगच्छन्ति। जगज्जन्मादिकारणं परमात्मैव इति वदन्तोऽपि सृष्टिप्रक्रियायाम् अणूनाम् उत्पादकत्वम् अङ्गीकुर्वन्ति। आत्मन आकाशः सम्भूतः, आकाशाद्वायुः, वायोरग्निः, अग्नेरापः, अद्भ्यः पृथिवी, पृथिव्यावोषधयः, ओषधीभ्यो अन्नम्, अन्नात् पुरुषः इति तत्तद्भूततन्मात्रेभ्यः महन्ति भूतानि जायन्त इत्युक्तम्। अत्र प्रकृते रजोवादग्रन्थः त्रिधा परिकल्पितः आत्मसर्गः, विश्वसृट्सर्गः, भूतसर्गः इति। प्रथमे आत्मसर्गे रजसः स्वरूपमुच्यते। रजो नाम अविभक्तः धूलिरूपेण दृश्यमानः अनुभूतः सृष्टेः मूलकारणं वस्तु। यदा द्यौः पृथिवी सूर्यचन्द्रौ नक्षत्राणि वायुवग्नि आपः इत्यादि किमपि नासीत्, तदा वर्तमानं वस्तु रजः। केवलं तत एव विश्वस्य
सृष्टेः मूलकारणत्वेन वर्तमानम् आरम्भणतत्त्वं रज इति रजस्सूत्रम् अत्र ग्रन्थे आरभ्यते। सूचनात् सूत्रं, सूत्रं नाम लक्षणम्। अत्र ग्रन्थे ग्रन्थकर्तृभिः सर्वत्र सूत्रनाम्ना व्यवहारः कृतः। ग्रन्थेऽस्मिन् 50 सूत्राणि सृष्टिप्रक्रियायां प्रतिपादितानि वर्तन्ते। प्रथमं स्तब्धानि रजांसि सर्वत्र दिक्षु विकीर्णानि निश्चलानि आसन्। तान्येव परस्परमेलनेन असदिति सदिति मनः प्राणयिति भूतानीति च परिणमन्ते इति प्रथमं रजस्सूत्रं। द्वितीयं मितिप्रज्ञासूत्रं। सृष्ट्याविर्भावः मितम् इति समृद्धम् इति च आसीत्। रजः सर्वमपि शान्ते ब्रह्मणि संलग्नम् इति, ततः तत्सङ्कल्पेन समृद्धम् इति च अत्र उच्यते। ग्रन्थकारः अत्र रजसः मिति समृद्धिः इति नामनि मैत्रायणी उपनिषत्तः सञ्जग्राह। तृतीयं प्रतानसूत्रं। प्रतानमित्युक्ते विस्तृतिः, विस्तारः। रजांसि चतुर्था विभज्यन्ते, गुणः, अणुः, रेणुः, स्कन्धः इति। गुणः अणुश्च अतीन्द्रियौ, रेणुः स्कन्धश्च इन्द्रियग्राह्यौ प्रत्यक्षविषयौ। गुण इत्येतत् बलम् इति, अणुरित्येतत् तदन्तर्गतशक्तिरिति, रेणुरिति अविभक्तम् एकं रज इति, स्कन्ध इति रेणूनां समूहः इति अत्र विवृतम्। एते सर्वे पुद्गलाख्यस्य शरीरस्य 4 भागाः इत्यभिवर्णितम्। गुणान्वोरेव भेदः यत् गुण इति सर्वव्यापिनी शक्तिः, अणुरिति शक्तिकेन्द्रात्मकं तत्त्वं, येन क्रिया उत्पद्यते। चतुर्थं संज्ञासूत्रं। रज इत्येतत् आपः जलरूपेण आविर्भवति। आप्नोतीत्यापः इति तद्व्युत्पत्तिः। इदं सर्वम् आप्नोत्, यदिदं किञ्च यदाप्नोत् तस्मादापः इति शतपथब्राह्मण वचनप्रकारेण रजांसि आप इति विव्रीयन्ते। अन्यानि कतिचन रजांसि सर्वगत्वात् वायुरिति व्यवह्रियन्ते। अन्यानि कतिचन रजांसि प्राण इति व्यपदिश्यन्ते। प्राण एव प्रजापतिः, सद्विधा, अजः प्रजाश्चेति। अजो नाम उत्पत्तिरहितः, प्रजा इति उत्पद्यमानाः। वायुरूपी प्राण एव सूत्रात्मा मातरिश्वा इति द्विधा भवति। मातरिश्वा इत्यस्य विश्वकर्मेति नामान्तरं। यः प्राण एव सप्तलोकान् सृजति। पंचमम् अन्वासंगसूत्रम्। अन्वासंगो नाम सम्बन्धः। रेणुनामकानि रजांसि कतिचन त्रिविधानि भवन्ति। अनुरक्तानि, विद्विष्टानि, समानि इति। येभिरेव नवीनं रूपम् अपूर्वं कर्म च उत्पद्यते। षष्ठं प्राणापानसूत्रं। कतिचन रजांसि प्रसारण आकुञ्चन कर्म कुर्वन्ति सत् प्राण अपान संज्ञां लभन्ते। एतान्येव रजांसि अग्निशोमाविति, सूर्यचन्द्राविति, उद्ग्राभ निर्ग्राभाविति, उदय प्रलयाविति, वृद्धिह्रासाविति च व्यपदिश्यन्ते। सर्वमेतत् तैत्तरीय संहिताम् अनुसृत्य असावादिद्य उद्यन् उद्ग्राभः एष निम्लोचन् निग्राभः इति वचनात् विव्रियते। तदनु येभिः रजोभिः प्रसर्गः निरोधः इति आविः तिरः इति सुप्तबलम् उत्थितबलम् इति अवस्थाः उत्पद्यन्ते। कैश्चित् कृष्ण शुक्ल रजोभिः दिवा च रात्रिश्च जायते। अहश्च कृष्णम् अहरर्जुनं च विवर्तते रजसि इति ऋग्वेदवचनं, विवर्तेते अहनी च क्रियैव इति ऋग्वेदवचनं च आश्रित्य
प्राण अपानावेव अहोरात्राणि भवन्ति। सप्तमम् उद्गीतसूत्रम्। उच्छ्वास निश्वास रूप प्राणक्रिया उद्गीतम् इत्युच्यते। इयं क्रिया चक्रमिव सदा प्रवर्तते। सीमानमागत्य विपर्ययेते इति रीत्या दिवारात्ररूपेण परिभ्रमन्ते। अष्टादशम् आदिसर्गः। आदिसर्गनाम्ना पर अनपेक्षाणि स्वगतरजांसि सृष्टेः प्राक् वर्तमानानि प्राणापाननामनि दशविधभेदान् कल्पयन्ति। ते च अग्निशोमसर्गः, आत्मसर्गः, आवरणसर्गः, अंडसर्गः, भूतसर्गः, त्रैलोक्यसर्गः, वेदसर्गः, यज्ञसर्गः, षड्जीवनीयसर्गः, अमृतमृत्युसर्गः इति। दशमं प्राक्सर्गसूत्रम्। अत्र अग्निशोमावेव विश्वस्य सर्जने कारणम् इत्युच्यते। ऋग्वेदीयमन्त्रः आपो भूयिष्ठ इत्येको अब्रवीत्, अग्निर्भूयिष्ठ इत्यन्यो अब्रवीत् इति मन्त्रानुसारेण आपः अग्निः इत्युभयम् अग्निशोमाविति व्यवह्रियते। एकादशम् आवपन सर्गसूत्रम्। अग्निशोमयोः आवपनम् आवासस्थानं घनद्रवरूपेण द्विधा भवति इति अत्र उच्यते। द्वादशं विश्वसृट् सर्गसूत्रम्। त्रिविध सृष्टि सौकर्यार्थम् अग्निरत्र त्रिधा विभज्य प्रतिपाद्यते इति निरूपितम्। त्रयोदशं यविष्ठसूत्रम्। अग्निशोमयोः मेलनेन प्राणशक्तिरुत्पद्यते। तस्याः जातवेदाः, ऋचक्षाः, नृमणाः, यविष्ठाः इति नामान्तराणि। अत्र सोमः अन्नम्, अग्निः अन्नादः। एतदुभयम् अविभाज्यम्। यागे आहुतिम् अग्निः स्वीकरोति तत्र सोमस्य उल्लेखः प्रत्येकशः न भवति। द्वयोरजोपि अयम् अग्निरेव इति अग्नेरेव तत्र उल्लेखः दृश्यते। चतुर्दशसूत्रं वैश्वानर अग्निसूत्रम्। प्राणाग्निः यविष्ठाः इति वैश्वानर एव व्यपदिश्यते। अयम् अग्निः त्रिविधः कीर्तितः। प्राज्ञः, तैजसः, वैश्वानरः इति। प्राज्ञ इति मनः, तैजस इति प्राणः, वैश्वानर इति पंचभूतानि वाक् च। चित् कृतिः भूतम् एतद्रूपेण चैतन्यं त्रिविधम्। माण्डूक्योपनिषदि ओंकार अक्षर विद्यायाम् इदं वर्णितमस्ति। ओमित्येतदक्षरम् इदं सर्वम्, तस्य उपव्याख्यानं भूतं भवत् भविष्यत् इति सर्वम् ओंकारमेव इति तद्वचनं। वैश्वानर शब्देन अग्नेः प्रतीतौ कारणमित्थमुच्यते। द्यौः, अंतरिक्षं, पृथिवी एतत्त्रयं विश्वमिति व्यपदिश्यते। अग्निः, आदित्यः, वायुः एतत्त्रयं प्राणरूपेण तन्नियमयन्ति इति शतपथब्राह्मणे प्रोच्यते। अग्निवायु आदित्यानां त्रयाणां देवानां वैश्वानर इति व्यवहारः। एवमेव पृथिवी अंतरिक्ष द्युवाञ्च त्रयाणां लोकानामपि वैश्वानर इति व्यवहारः। वसु रुद्र आदित्यानां त्रयाणां गुणदेवतानामपि वैश्वानर शब्द व्यवहारः। गार्हपत्य दक्षिणाग्नि आहवनीयानां त्रयाणाम् अग्नीनामपि वैश्वानर शब्द व्यवहारः वर्तते। एतत् त्रिकादिकं क्रमशः चक्ररूपेण परिवर्तते। अतः वैश्वानर पदं वेदेषु वेदमन्त्रेषु बहुस्थलेषु भिन्नार्थेषु गृह्यते। पंचदशसूत्रं तैजसाग्निसूत्रम्। तैजसाग्निः प्राण इति व्यपदिश्यते। अयमेव मातरिश्वा, विश्वकर्मा, विवस्वान् इति नामभिरपि प्रतीयते। मातरिश्वा इत्येतत् शक्तेः स्वरूपम्। एकत्र विवस्वता सूर्येण, अपरत्र भूतसङ्घातेन च संयुज्यते। वैद्युताग्निः मध्यप्राणः।
अंतरिक्षे इंद्रनाम्ना वरीवर्ति स एव जनन समये मातृगर्भे शिशोः प्राणवायुर्भवति वैद्युताग्निः अग्निशोमयोः संयोगेन उत्पद्यते एवं रीत्या चतुश्चत्वारिंशत् सूत्राणि अत्र ग्रन्थे आचार्यैः प्रत्यपादिष्यत। एवं रीत्या इतोपि महान् कालः अपेक्षितः, परन्तु